ओम सूर्यदेवाय नमः। अथ सूर्यस्तुतिः। सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहं। श्रीरामपूजितं भानुं तमो राक्षसहारकं शुद्धस्त्वप्रबोधं तं भानिधिं प्रणमाम्यहं। चक्षुर्दीपप्रकाशं च अनन्तक्षुविकाशकं शिराशिरदृढीकारं भानिधिं प्रणमाम्यहं। जीवदं जीवसंरक्ष्यं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशकं दौर्बल्यापुहनं मित्रं भानिधिं प्रणमाम्यहम्। पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजाक्रं भानिधिं प्रणमाम्यहं। सप्तास्वररथायानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहं। हिं संहति विद्रावं गङ्गाप्रवाहभासुरं हिमशेखरशाभासं भानिधिं प्रणमाम्यहम्। उषे गाङ्गेयरागाभं सञ्जानानच्च विद्युतिं ध्यानं प्रशान्तिहिमयाष्टं भानिधिं प्रणमाम्यहं। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलाय नभाकोश मह्यं देहि सुमङ्गलं। त्यागराज गुरुस्वामी शिष्या पुष्पासुगीतकं सूर्यनारायण स्तोत्रम् आयुरारोग्यदं शुभम्। इति सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहं। श्रीरामपूजितं भानुं तमो राक्षसहारकं शुद्धस्त्वप्रबोधं तं भानिधिं प्रणमाम्यहं। चक्षुर्दीपप्रकाशं च अनन्तक्षुविकाशकं शिराशिरदृढीकारं भानिधिं प्रणमाम्यहं। जीवदं जीवसंरक्ष्यं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशकं दौर्बल्यापुहनं मित्रं भानिधिं प्रणमाम्यहं। पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजाक्रं भानिधिं प्रणमाम्यहं। सप्तास्वररथायानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहं। हिं संहति विद्रावं गङ्गाप्रवाहभासुरं हिमशेखरशाभासं भानिधिं प्रणमाम्यहम्। उषे गाङ्गेयरागाभं सञ्जानानच्च विद्युतिं ध्यानं प्रशान्तिहिमयाष्टं भानिधिं प्रणमाम्यहं। मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं। मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलाय नभाकोश मह्यं देहि सुमङ्गलं। त्यागराज गुरुस्वामी शिष्या पुष्पासुगीतकं सूर्यनारायण स्तोत्रम् आयुरारोग्यदं शुभम्। इति सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहं। श्रीरामपूजितं भानुं तमो राक्षसहारकं शुद्धस्त्वप्रबोधं तं भानिधिं प्रणमाम्यहं। चक्षुर्दीपप्रकाशं च अनन्तक्षुविकाशकं शिराशिरदृढीकारं भानिधिं प्रणमाम्यहं। जीवदं जीवसंरक्ष्यं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम्। आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशकं दौर्बल्यापुहनं मित्रं भानिधिं प्रणमाम्यहं। पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजाक्रं भानिधिं प्रणमाम्यहम्। सप्तास्वररथायानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम्।
हिम संहति विद्रावं गङ्गाप्रवाहभासुरं हिमशेखरशाभासं भानिधिं प्रणमाम्यहम् उषे गाङ्गेय रागाभं सञ्जानानच्च विद्युतिं ध्यानं प्रशान्ति हिमयाष्टं भानिधिं प्रणमाम्यहम् मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारंगाय सुमङ्गलं मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलाय नभाकोश मह्यं देहि सुमङ्गलं त्यागराज गुरुस्वामी शिष्या पुष्पासु गीतकं सूर्यनारायण स्तोत्रम् आयुरारोग्यदं शुभम् इति सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मय स्वरूपं तं भानिधिं प्रणमाम्यहम् श्रीराम पूजितं भानुं तमो राक्षसहारकं शुद्धस्त्वप्रबोधं तं भानिधिं प्रणमाम्यहम् चक्षुर्दीपप्रकाशं च अनन्तक्षुविकाशकं शिराशिरदृढीकारं भानिधिं प्रणमाम्यहम् जीवदं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम् आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशकं दौर्बल्यापुहनं मित्रं भानिधिं प्रणमाम्यहम् पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजाक्रं भानिधिं प्रणमाम्यहम् सप्तास्वररथायानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम् हिम संहति विद्रावं गङ्गाप्रवाहभासुरं हिमशेखरशाभासं भानिधिं प्रणमाम्यहम् उषे गाङ्गेय रागाभं सञ्जानानच्च विद्युतिं ध्यानं प्रशान्ति हिमयाष्टं भानिधिं प्रणमाम्यहम् मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारंगाय सुमङ्गलं मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलाय नभाकोश मह्यं देहि सुमङ्गलं त्यागराज गुरुस्वामी शिष्या पुष्पासु गीतकं सूर्यनारायण स्तोत्रम् आयुरारोग्यदं शुभम् इति सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मय स्वरूपं तं भानिधिं प्रणमाम्यहम् श्रीराम पूजितं भानुं तमो राक्षसहारकं शुद्धस्त्वप्रबोधं तं भानिधिं प्रणमाम्यहम् चक्षुर्दीपप्रकाशं च अनन्तक्षुविकाशकं शिराशिरदृढीकारं भानिधिं प्रणमाम्यहम् जीवदं जीवसंरक्षं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम् आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशकं दौर्बल्यापुहनं मित्रं भानिधिं प्रणमाम्यहम् पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजाक्रं भानिधिं प्रणमाम्यहम् सप्तास्वररथायानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम् हिम संहति विद्रावं गङ्गाप्रवाहभासुरं हिमशेखरशाभासं भानिधिं प्रणमाम्यहम् उषे गाङ्गेय रागाभं सञ्जानानच्च विद्युतिं ध्यानं प्रशान्ति हिमयाष्टं भानिधिं प्रणमाम्यहम् मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारंगाय सुमङ्गलं मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलाय नभाकोश मह्यं देहि सुमङ्गलं त्यागराज गुरुस्वामी शिष्या पुष्पासु गीतकं सूर्यनारायण स्तोत्रम् आयुरारोग्यदं शुभम् इति सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मय स्वरूपं तं भानिधिं प्रणमाम्यहम् श्रीराम पूजितं भानुं तमो राक्षसहारकं शुद्धस्त्वप्रबोधं तं भानिधिं प्रणमाम्यहम् चक्षुर्दीपप्रकाशं च अनन्तक्षुविकाशकं
शिराशिरदृढीकारं भानिधिं प्रणमाम्यहं जीवदं जीवसंरक्ष्यं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम् आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशकं दौर्बल्यापुहनं मित्रं भानिधिं प्रणमाम्यहम् पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजाक्रं भानिधिं प्रणमाम्यहम् सप्तास्वरथायानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम् हिं संहति विद्रावं गङ्गाप्रवाहभासुरं हिमशेखरशाभासं भानिधिं प्रणमाम्यहम् उषे गाङ्गेयरागाभं सञ्जानानच्च विद्युतिं ध्यानं प्रशान्तिहिमयाष्टं भानिधिं प्रणमाम्यहम् मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलाय नभाकोश मह्यं देहि सुमङ्गलं त्यागराज गुरुस्वामी शिष्या पुष्पासुगीतकं सूर्यनारायण स्तोत्रम् आयुरारोग्यदं शुभम् इति सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहम् श्रीरामपूजितं भानुं तमो राक्षसहारकं शुद्धस्त्वप्रबोधं तं भानिधिं प्रणमाम्यहम् चक्षुर्दीपप्रकाशं च अनन्तक्षुविकाशकं शिराशिरदृढीकारं भानिधिं प्रणमाम्यहम् जीवदं जीवसंरक्ष्यं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम् आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशकं दौर्बल्यापुहनं मित्रं भानिधिं प्रणमाम्यहम् पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजाक्रं भानिधिं प्रणमाम्यहम् सप्तास्वरथायानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम् हिं संहति विद्रावं गङ्गाप्रवाहभासुरं हिमशेखरशाभासं भानिधिं प्रणमाम्यहम् उषे गाङ्गेयरागाभं सञ्जानानच्च विद्युतिं ध्यानं प्रशान्तिहिमयाष्टं भानिधिं प्रणमाम्यहम् मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलाय नभाकोश मह्यं देहि सुमङ्गलं त्यागराज गुरुस्वामी शिष्या पुष्पासुगीतकं सूर्यनारायण स्तोत्रम् आयुरारोग्यदं शुभम् इति सूर्यनारायणं देवं सर्वलोकप्रकाशकं ज्योतिर्मयस्वरूपं तं भानिधिं प्रणमाम्यहम् श्रीरामपूजितं भानुं तमो राक्षसहारकं शुद्धस्त्वप्रबोधं तं भानिधिं प्रणमाम्यहम् चक्षुर्दीपप्रकाशं च अनन्तक्षुविकाशकं शिराशिरदृढीकारं भानिधिं प्रणमाम्यहम् जीवदं जीवसंरक्ष्यं जीवशक्तिप्रदीपकं जीवनाधाररश्मिं तं भानिधिं प्रणमाम्यहम् आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशकं दौर्बल्यापुहनं मित्रं भानिधिं प्रणमाम्यहम् पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजाक्रं भानिधिं प्रणमाम्यहम् सप्तास्वरथायानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम् हिं संहति विद्रावं गङ्गाप्रवाहभासुरं हिमशेखरशाभासं भानिधिं प्रणमाम्यहम् उषे गाङ्गेयरागाभं सञ्जानानच्च विद्युतिं ध्यानं प्रशान्तिहिमयाष्टं भानिधिं प्रणमाम्यहम् मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं
मयेति कीर्तितादित्य मह्यं देहि निरामयं मंगलायन भाकोश मध्यम देहि सुमंगलम त्यागराज गुरुस्वामी शिष्या पुष्पासुगीतकं सूर्यनारायण स्तोत्रम आयुरारोग्यदं शुभम इति सूर्यनारायणं देवं सर्वलोक प्रकाशकं ज्योतिर्मय स्वरूपं तं भानिधिं प्रणमाम्यहम् श्रीराम पूजितं भानुं तमो राक्षसहारकं शुद्धस्त्व प्रबोधं तं भानिधिं प्रणमाम्यहम् चक्षुर्दीप प्रकाशं च अनन्तक्षु विकाशकं शिराशीरदृढीकारं भानिधिं प्रणमाम्यहम् जीवदं जीव संरक्ष्यं जीवशक्ति प्रदीपकं जीवनाधार रश्मिं तं भानिधिं प्रणमाम्यहम् आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशकं दौर्बल्यापुहनं मित्रं भानिधिं प्रणमाम्यहम् पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजाक्रं भानिधिं प्रणमाम्यहम् सप्तास्वररथायानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम् हिं संहति विद्रावं गङ्गाप्रवाहभासुरं हिमशेखरशाभासं भानिधिं प्रणमाम्यहम् उषे गाङ्गेये रागाभं सन्ध्यानानच्च विद्युतिं ध्यानं प्रशान्तिहिमयाष्टं भानिधिं प्रणमाम्यहम् मंगलम सूर्यदेवाय आदित्याय सुमंगलम मंगलम द्युतिमालाय सारंगाय सुमंगलम मयेति कीर्तितादित्य मह्यं देहि निरामयं मंगलायन भाकोश मध्यम देहि सुमंगलम त्यागराज गुरुस्वामी शिष्या पुष्पासुगीतकं सूर्यनारायण स्तोत्रम आयुरारोग्यदं शुभम इति सूर्यनारायणं देवं सर्वलोक प्रकाशकं ज्योतिर्मय स्वरूपं तं भानिधिं प्रणमाम्यहम् श्रीराम पूजितं भानुं तमो राक्षसहारकं शुद्धस्त्व प्रबोधं तं भानिधिं प्रणमाम्यहम् चक्षुर्दीप प्रकाशं च अनन्तक्षु विकाशकं शिराशीरदृढीकारं भानिधिं प्रणमाम्यहम् जीवदं जीव संरक्ष्यं जीवशक्ति प्रदीपकं जीवनाधार रश्मिं तं भानिधिं प्रणमाम्यहम् आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशकं दौर्बल्यापुहनं मित्रं भानिधिं प्रणमाम्यहम् पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं तेजस्करं सुतेजाक्रं भानिधिं प्रणमाम्यहम् सप्तास्वररथायानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहम् हिं संहति विद्रावं गङ्गाप्रवाहभासुरं हिमशेखरशाभासं भानिधिं प्रणमाम्यहम् उषे गाङ्गेये रागाभं सन्ध्यानानच्च विद्युतिं ध्यानं प्रशान्तिहिमयाष्टं भानिधिं प्रणमाम्यहम् मंगलम सूर्यदेवाय आदित्याय सुमंगलम मंगलम द्युतिमालाय सारंगाय सुमंगलम मयेति कीर्तितादित्य मह्यं देहि निरामयं मंगलायन भाकोश मध्यम देहि सुमंगलम त्यागराज गुरुस्वामी शिष्या पुष्पासुगीतकं सूर्यनारायण स्तोत्रम आयुरारोग्यदं शुभम इति सूर्यनारायणं देवं सर्वलोक प्रकाशकं ज्योतिर्मय स्वरूपं तं भानिधिं प्रणमाम्यहम् श्रीराम पूजितं भानुं तमो राक्षसहारकं शुद्धस्त्व प्रबोधं तं भानिधिं प्रणमाम्यहम् चक्षुर्दीप प्रकाशं च अनन्तक्षु विकाशकं शिराशीरदृढीकारं भानिधिं प्रणमाम्यहम् जीवदं जीव संरक्ष्यं जीवशक्ति प्रदीपकं जीवनाधार रश्मिं तं भानिधिं प्रणमाम्यहम् आरोग्याधिपतिं वन्दे व्याध्यादिभयनाशकं दौर्बल्यापुहनं मित्रं भानिधिं प्रणमाम्यहम् पाटिताज्ञानकूहं तं ज्ञानप्रकाशभास्करं
तेजस्करं सुतेजाक्रं भानिधिं प्रणमाम्यहं सप्तास्वरथायानं तं सत्त्वश्वेतप्रकाशिनं सप्तश्लोकप्रसन्नं च भानिधिं प्रणमाम्यहं हिं संहति विद्रावं गङ्गाप्रवाहभासुरं हिमशेखरशाभासं भानिधिं प्रणमाम्यहम् उषे गाङ्गेय रागाभं सञ्जानानच्च विद्युतिं ध्यानं प्रशान्ति हिमयाष्टं भानिधिं प्रणमाम्यहं मङ्गलं सूर्यदेवाय आदित्याय सुमङ्गलं मङ्गलं द्युतिमालाय सारङ्गाय सुमङ्गलं मयेति कीर्तितादित्य मह्यं देहि निरामयं मङ्गलाय नभाकोश मह्यं देहि सुमङ्गलं त्यागराज गुरुस्वामी शिष्या पुष्पासु गीतकं सूर्यनारायण स्तोत्रम् आयुरारोग्यदं शुभम् इति श्री सूर्यस्तुतिः श्री सूर्यार्पणमस्तु। ओम श्री सूर्यदेवाय नमः।